श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशंकरं लोकशंकरं। सर्वेभ्यः श्रोतृभ्यः नमांसि भूयांसि। अद्य शंकरभगवत्पादानां जन्मदिवसः। अस्मिन् शुभावसरे भगवत्पादानां चरणकमलौ संस्मर्तुं तेषां चरितं च स्मृतिपथम् आनेतुं तस्मात् स्फूर्तिं प्राप्तुं च अवकाशः लब्धः। इमम् अवकाशं मह्यं दत्तवन्तः अद्वैत अकाडेमी संस्थायाः निर्वाहकाः। तेभ्यः प्रथममहं कार्तज्ञं प्रकटयामि। भगवत्पादान् अधिकृत्य यत्किञ्चित् संस्कृते भाषणं कृतं चेत् वरं भवति इति सूचना दत्ता। तदनुसारेण यत्किञ्चित् संस्कृते वक्तुं प्रयतिष्ये। संस्कृतछात्राः नन्दन्ति इति मन्ये। यदि भारतदेशे वैदिकसंस्कृतिः इदानीं जीवति चेत् तस्य कारणं भगवत्पादानां कृषिरेव इति वचनम् अतिशयोक्तिं न भजति इति मन्ये। जगति अनेके महान्तः दार्शनिकाः आसन्। अधुनापि दार्शनिकाः विद्यन्ते। परन्तु दार्शनिकाः केवलं दार्शनिकाः एव भवन्ति, अर्थात् ग्रन्थरचने निपुणाः भवन्ति, सिद्धान्तप्रतिपादने निपुणाः भवन्ति, अथवा प्रायेण समकालीनसिद्धान्तान् समीक्ष्य तेषां मूल्याङ्कनं कृत्वा स्वकीयसिद्धान्तस्थापने निरताः भवन्ति। एषा स्थितिः। परन्तु भगवत्पादानां विषये महत् वैलक्षण्यं दृश्यते। भगवत्पादाः एतादृशाः दार्शनिकाः न, महद् वैलक्षण्यं दृश्यते। आचार्यशङ्कराः स्वकीयं सिद्धान्तमिति न किञ्चित् प्रतिपादितवन्तः। तैः प्रतिपादितसिद्धान्तः पूर्वस्मात् कालादागतसिद्धान्तः, औपनिषदं सिद्धान्तः एव परम्परागतः, गुरुभिः गोविन्दभगवत्पादैः परमगुरुभिः गौडपादाचार्यैः प्रतिपादितः, ततः प्रागपि व्यासेन अशुकेन इत्यादि महामुनिभिः महामहर्षिभिः प्रतिपादितः। तमेव सिद्धान्तं पलयितुं, तमेव सिद्धान्तं प्रचारे आनेतुं, तमेव सिद्धान्तं संस्थापयितुं च कार्यं कृतवन्तः श्रीशङ्कराचार्याः। ते न केवलं प्रस्थानत्रयस्य भाष्यकर्तारः, भाष्याणां रचनम् अकुर्वन्, न केवलं भाष्याणां कर्तारः अपि तु धर्मप्रचारकाः आसन्। दार्शनिकाः कदापि धर्मप्रचारकाः न भवन्ति, समाजक्षेत्रे कार्यशीलिनः न भवन्ति। परन्तु शङ्कराचार्याणां विषयः अन्यत्। अतः ते धर्मप्रचारकाः, वेदान्तसिद्धान्तस्य प्रचारकाः, षण्मतस्थापकाः अपि, तदपि वयं पश्यामः, षण्मतस्थापकाः, समाजसङ्घटने अपि कार्यशीलिनः आसन्। देशस्य चतुसृषु दिक्षु पर्यटनं कृत्वा मठानां स्थापनमपि अकुर्वन्। अयं तेषां परिचयः। अत एव भगवत्पादान् अवतारपुरुषाः इति गणयामः वयं। भगवत्पादाः साक्षात् परमशिवस्य अवतारभूताः इति वयं सर्वे गणयामः। परन्तु यदा यदा कञ्चन महात्मानं यदि वयम् अवताररूपेण गणयामः तदा किं भवति? तदा तेषां भजने वा स्तोत्रकरणे वा सङ्कीर्तने वा सन्तुष्टा भवेमः। किं भवति इत्युक्ते तेषां वचनं न शृणुमः, तेषां उपदेशं न शृणुमः, एवं स्थितिः भवति। शङ्कराचार्यानपि परमशिवस्य अवताररूपेण गणयामः चेत् किं भवति? तेषां सहस्रनामावली अपि वर्तते। सहस्रनामावल्याः पठनं कुर्मः, अष्टोत्तरशतनामावल्याः वा पठनं कुर्मः, तेन वयं कृतकृत्याः पुण्यजीविनः, पुण्यं प्राप्ताः, आत्मानं धन्यं मन्यमानाः, सन्तुष्टाः भवामः। वयं कृतकृत्याः इति मन्यामहे। ते अवतारपुरुषाः, वयं तु वराकाः, किं कुर्मः? ते सर्वाणि कार्याणि कुर्वन् वयं तु वराकाः न किमपि कर्तुं शक्नुमः इति स्वकीयम् अलसत्वमपि समर्थयितुं शक्नुमः।
एवं समर्थनमपि कुर्मः तदेव भवति। अतः यद्यपि अस्माकं भगवत्पादान् प्रति महती श्रद्धा वर्तते, अत्यन्तम् आदरः अत्यन्तम् आदरमपि वर्तते, तथापि पूजादिकस्य अपेक्षया तैः प्रतिपादितस्य सिद्धान्तम् अवगाह्य वयं प्रचारं कुर्मः चेत् ऋषिऋणाद् विमुक्ता भवेम इति मन्ये। अत एव मम भाषणे इदानीं शङ्कराचार्याणां महिमानां कीर्तनं न करोमि। कथं ते परकायप्रवेशं कृतवन्तः, कथं ते अनङ्गशास्त्रपरिशीलनेनापि, अयं शब्दः अनङ्गशास्त्रपरिशीलनमिति शब्दः शङ्करविजयानां ग्रन्थे वर्तते, अनङ्गशास्त्रपरिशीलनेनापि ब्रह्मचार्यवृते एव परिनिष्ठिताः इत्यादीन् विषयान् पार्श्वे निधाय भगवत्पादानां चरितात् कथं वा वयम् अधुनातनकाले स्फूर्तिं प्राप्नुमः इत्येवं विषयम् अधिकृत्य किञ्चित् वदिष्यामि। प्रथमतया समकालीनसिद्धान्तानां विषये भगवत्पादाः किमकुर्वन् इति किञ्चित् चिन्तयामः। समकालीनसिद्धान्ताः इत्युक्ते तेषां समये मुख्यप्रतिद्वन्द्विनः पूर्वपक्षिणश्च, प्रतिद्वन्द्वी इत्युक्ते पूर्वपक्षी अपि, पूर्वपक्षिणः मीमांसकाः एकत्र, साङ्ख्याः एकत्र, अन्यत्र बौद्धाः। मीमांसकाः साङ्ख्याः यद्यपि वेदमतानुयायिनः, तैरपि कदा कदा श्रुतिविरुद्धानि अर्थानि स्वीकृतानि, श्रुतिविरुद्धाः अर्थाः स्वीकृताः तैः, अतः तेषां खण्डनं करणीयमासीत्। बौद्धाः वेदमतानुयायिनः न, वेदनिन्दकाः ते, नास्तिकाः अपि। सो अतः मीमांसकाः कुमारिलभट्टस्य अनुयायिनः, ते यद्यपि वैदिकधर्मपालने एव निरताः, तथापि कर्मठाः, कर्मठ इति शब्दं वयं जानीमः, कर्मठ इत्युक्ते एक्स्ट्रीम् रिचुवलिस्ट्, ते अतीव कर्मठाः भवन्ति। ते केवलं कर्मजडाः अपि, कर्मठ, कर्मजड, वेदाभ्यासजड इत्यादि शब्दाः अपि वर्तन्ते, कर्मजडाः। कर्मणा एव मोक्षं प्राप्यते, मोक्षं लभ्यते इत्येवं वादिनः। पर तेषां कश्चित् सूत्रमपि वर्तते, कञ्चित् सूत्रमपि, आम्नायस्य क्रियार्थत्वात् आनर्थक्यम् अतदर्थानाम् इति जैमिनीयसूत्रमपि वर्तते। सो उपनिषद् इति ज्ञानप्रधानग्रन्थभागः यद्वर्तते तस्य प्राधान्यं न किञ्चिदस्ति। आम्नायः क्रियार्थः, अतः संहिताभागस्य एव प्राधान्यं, न तु उपनिषद्भागस्य इति तेषां मतम्। सो एवम् उपनिषदं तत्त्वम् अनादृत्य ते केवलं ज्ञानशत्रवः इत्यतः औपनिषदं तत्त्वम् अनादृत्य केवलं कर्ममार्गे एव अस्थिताः, तत्त्वज्ञानात् दूरीभूताः। अत एव तेषां खण्डनं करणीयमासीत् श्रीशङ्कराचार्यैः। अत एव सर्वत्र भाष्यग्रन्थेषु सर्वत्रापि प्रथमं तावत् मीमांसकानां खण्डनं दृश्यते। ज्ञानकर्मसमुच्चयवादस्य खण्डनं सर्वत्र पश्यामः, भगवद्गीताभाष्ये पश्यामः, उपनिषद्भाष्येषु अपि सम्बन्धभाष्ये एव इमं विषयं वयं पश्यामः। साङ्ख्यानां विषये साङ्ख्याः किञ्चित् उच्चकोट्यां वर्तन्ते। ते यद्यपि प्रकृतिपुरुषविवेकं कृतवन्तः, तेषां सुपीरियारिटि इत्युक्ते प्रकृतिपुरुषविवेकं कृतवन्तः, तथैव चतुर्विंशतितत्त्वानां सङ्ख्यानमपि कृतवन्तः। चतुर्विंशतितत्त्वानां सङ्ख्यानं साङ्ख्यैः एव कृतं। तत्रापि यत् श्रुतिविरुद्धं नास्ति, अथवा यदि श्रुतिसम्मतं भवति तत् अस्माभिरपि अङ्गीक्रियते। यत् श्रुतिविरुद्धं नास्ति, श्रुतिसम्मतं भवति, तदपि शङ्कराचार्यैः अङ्गीकृतं। यद्यत् श्रुतिविरुद्धं तदेव निराकृतम्। अत्र साङ्ख्यानां विषये ते किं कृतवन्तः, ते वस्तुद्वयं प्रत्यपादयन्। वस्तुद्वयम् इत्युक्ते प्रकृतिः पुरुषः इति वस्तुद्वयं वर्तते, पुरुषः अन्यः, प्रकृतिः अन्या, प्रकृतिः स्वतन्त्रा इति तेषां मतिः। प्रकृतिस्वतन्त्रा नास्ति, प्रकृतिः केवलं मायावच्छिन्नं चैतन्यमेव तत्
इति अस्माकं सिद्धान्तः वेदान्तसिद्धान्तः वेदान्तसिद्धान्तः इत्युक्ते उपनिषत्सिद्धान्तः ब्रह्म निर्गुणब्रह्म कश्चन निर्गुणब्रह्म इति कञ्चित् तत्त्वं सत्यं ज्ञानमनन्तं कर्म इति सूत्रीकृतं तस्मिन् प्रकटितः प्रकटिता माया तदेव प्रकृतिः मायायां से व्यक्त व्यक्तरूपः एव प्रकृतिः इति अस्माकं सिद्धान्तः सो ते अपि जगतः स्वातन्त्र्यं ते इत्युक्ते सांख्याः जगतः स्वातन्त्र्यं प्रत्यपादयन् अत एव तैः अपि तेषामपि निराकरणं कृतं शङ्कराचार्यैः अनन्तरं तु बौद्धाः बौद्धानां विषये बौद्धाः निरीश्वरवादिनः ईश्वरस्य विषये गौतमबुद्धः न किञ्चित् अवदन् बुद्धः न किञ्चित् अवदत् क्षणिकविज्ञानवादिनश्च बुद्धः किम् अवदत् इति न कोऽपि जानाति बुद्धस्य हस्तलिखिताः ग्रन्थाः न सन्ति तेषाम् अनन्तरं द्वि अथवा त्रिशत वर्षेभ्यः अनन्तरं तेषाम् अनुयायिनः केचन एकत्र मिलित्वा तेषां सिद्धान्तानां बौद्धसिद्धान्तानां सङ्कलनं कृतवन्तः तदेव इदानीं लभ्यते अतः गौतमबुद्धः स्वयं किमुक्तवान् इति वयं न जानीमः परन्तु तेषां वादे क्षणिकविज्ञानवादः वर्तते बाह्यानुमेयवादः वर्तते एवं चत्वारः वादाः बौद्धविभागाः दृश्यन्ते तेषामपि खण्डनं कृतं शङ्कराचार्यैः इदानीम् अन्यः एवं समकालीनसिद्धान्तानां सम्यक् संलोडनं कृत्वा यद्यत् वेदबाह्यं वर्तते तद् निरस्य यद् वेदसम्मतं भवति तद् अङ्गीकृत्य एवं शङ्कराचार्याणां सिद्धान्तः वर्तते अन्यः द्वितीयः विषयः धर्मप्रचारः प्रचारस्य प्रामुख्यं महद्वर्तते कस्यचित् धर्मस्य रक्षणे प्रचारस्य अत्यन्तं प्राधान्यं वर्तते सिद्धान्तस्य बलम् अस्तु वा न वा प्रचारः यदि भवति चेत् सर्वे जनाः तस्मिन् विश्वासं कुर्वन्ति अधुनातनकाले वयं पश्यामः टी वी माध्यमेषु अन्येषु माध्यमेषु अपि वयं पश्यामः फेनकखण्डस्य अड्वर्टैस्मेण्ट् इति दृश्य पश्यामः फेनकखण्ड इत्युक्ते सोप् कस्यचित् फेनकखण्डस्य अड्वर्टैस्मेण्ट् भवति कियान् कोलाहलः भवति तस्य कृते अथवा चाकलेहस्य चाकलेट् अड्वर्टैस्मेण्ट् तस्य कृते कियान् कोलाहलः वर्तते अधुनातनकाले वयम् एतत्सर्वं जानीमः एवमेव ये अस्माकं वैदेशीयाः अपि एवमेव कुर्वन्ति वैदेशीयाः स्वमतसंस्थापनाय स्वमतप्रचाराय एवमेव कुर्वन्ति स्वकीयं मतं स्थापयितुं ते कीदृशं कोलाहलं कुर्वन्ति अस्माकं देशे इत्यपि वयं जानीमः इमं विषयं बहोः कालात् प्रागेव श्रीशङ्कराचार्यैः ज्ञातमासीत् अत एव ते गीताभाष्ये वदन्ति गुणाधिकैः गृहीतः अनुष्ठीयमानश्च धर्मः प्रचयं गमिष्यति भवान् स्मरति वा गीताभाष्ये सम्बन्धभाष्ये एव अस्माभिः पठितमासीत् गुणाधिकैः गृहीतः अनुष्ठीयमानश्च धर्मः प्रचयं गमिष्यति अत एव श्रीकृष्णः अर्जुनमुद्दिश्य धर्ममुपदिष्टवान् अर्जुनः गुणाधिकः पुरुषः तेन अनुष्ठितः धर्मः प्रचुरं गमिष्यति इति मत्वा तस्मै उपदेशं कृतवान् सो तदेव अतः स्वेन अत एव शङ्कराचार्य अपि स्वेन उक्तप्रकारेण देशस्य चतुसृषु दिक्षु विजये यात्रामकुर्वन् पण्डितैः सह गोष्ठीः अकुर्वन् ज्ञानमार्गस्य प्रतिष्ठापनमपि अकुर्वन् अधुना समाजस्य सङ्घटनविषये शङ्कराचार्याः किमकुर्वन् इति पश्यामः समाजस्य सङ्घटनविषये समाजे शान्तिस्थापने च कियती श्रद्धा आसीत् कियती आस्था आसीत् भगवत्पादानाम् इति द्रष्टव्यं भवति तदानीन्तनकाले देशे विभिन्नप्रदेशेषु विभिन्नपरम्पराः आसन् विभिन्नप्रदेशेषु भिन्नभिन्नपरम्पराः सम्प्रदायाः आसन् शङ्करभगवत्पादानां जीवितचरितं शङ्करविजयं यदि पश्यामः तत्र
द्विसप्तति संप्रदायः आसन् इति दृश्यते द्विसप्तति 72 संप्रदायः अधुनातन काले वयं कल्ट्स इति अपि वदामः द्विसप्तति संप्रदायः आसन् केचित् संप्रदायः वैदिकाः बहवः अवैदिकाश्च आसन् अवैदिकाश्च बहवः संप्रदायः आसन् तेषां मिथः अमंग देम तेषां मिथः स्पर्धा अपि आसीत् एव बहवः जनाः यथा कापालिकाः शपणकाः अन्ये शवपूजकाः अन्ये वाममार्गानुसारिणः इत्येवं बहवः अवैदिक से मत अवैदिकपरम्पराः अपि बह्व्यः अवैदिकपरम्पराः अपि आसन् तेषां खण्डनमपि करणीयमासीत् धर्मस्य ह्रासः जायमानः आसीत् अतः तान् सर्वान् परीक्ष्य तेषु सम्प्रदायेषु अवैदिकसम्प्रदायाः के सन्ति तान् पृथक्कृत्य तान् निरस्य वैदिकसम्प्रदायान् एकीकृत्य वैदिकसम्प्रदायाः अपि आसन् वैदिकसम्प्रदायान् एकीकृत्य तेषां संस्थापनं कृतवान् संस्थापनं केन मार्गेण कृतवन्तः ते सर्वे अपि औपनिषदसिद्धान्तमेव वदन्ति तैः प्रतिपादितः ब्रह्म यद् यः वर्तते तैः प्रतिपादितः इत्युक्ते विष्णुर्वा भवतु शिवः वा भवतु गणेशो वा भवतु तानि सर्वाणि रूपाण्यपि एकस्य ब्रह्मणः एव रूपाणि इति प्रत्यपादयन् श्रीशङ्कराचार्याः अने अवैदिकान् निरस्य वैदिकान् पृथक्कृत्य षण्मतान् उपनिषन्मतस्य छत्राधिपत्ये आनीतवन्तः उपनिषत् छत्राधिपत्यम् एकस्मिन् इन् अण्डर् वन् अम्ब्रेला आनीतवन्तः ते के कानि मतानि इत्युक्ते वैष्णव शैव शाक्तेय गाणापत्यं सौरं कौमारम् इति षण्मताः षण्मतानि षण्मतानां स्थापनं कृतं तैः इत्यतः षण्मतस्थापकाचार्य इत्यपि तेषाम् अभिधानं वर्तते न केवलं तत् सर्वान् देवान् उद्दिश्य स्तोत्राण्यपि अरचयन् बहूनि स्तोत्राणि रचितानि शङ्कराचार्यैः पञ्चायतनपूजानाम्नीं काञ्चित् व्यवस्थामपि अकुर्वन् सर्वाणि रूपाणि एकस्य परब्रह्मणः परमात्मनः रूपाण्येव एव इत्यपि इतीमं भावम् अस्माकं मनसि अधुनापि दृढं वर्तते इत्यतः कारणं श्रीशङ्कराचार्याणां योगदानमेव शङ्कराचार्याणां कृषिरेव यदि शङ्कराचार्यः एवं न अकरिष्यन् तदा इदानीम् अस्माकम् एवं भावना न अभविष्यत् अयं भावः अस्माकं मनसि न अभविष्यत् अन्यः विषयः अस्माकं देशे शास्त्रचर्चा नाम कश्चित् सम्प्रदायः आसीत् शास्त्रचर्चा इति सम्प्रदायः आसीत् अधुनापि वर्तते राजानाम् आस्थानेषु भिन्नसम्प्रदायस्थैः पण्डितैः स्वकीयस्य सिद्धान्तस्य प्रतिपादनं क्रियमाणः आसीत् सिद्धान्तस्य प्रतिपादनं तदनन्तरं वादः इति प्रचलति स्म वादः इत्युक्ते वयं जानीमः गीताभाष्ये अस्माभिः पठितं वादो नाम सत्यान्वेषणाय चर्चा न तु स्वमतस्थापनाय वा परस्य निन्दार्थं वा परस्य परमतस्य खण्डनार्थं वा भवति वादो नाम सत्यान्वेषणार्थमेव भवति अत एव भगवान् अपि वदति वादः प्रवदतामहम् इति तदपि उक्तं भगवता श्रीकृष्णेन सत्यं नाम भगवतः स्वरूपमेव सो अत एव भगवत्पादाः अपि देशे विभिन्नप्रान्तेषु पण्डितैः सह वादमकुर्वन् तैः किं कृतं द्वयोः स्तरयोः तात्विकस्तरे इत्युक्ते पारमार्थिकस्तरे औपनिषत्सिद्धान्तस्य प्रतिपादनम् अत अनन्तरं व्यावहारिकस्तरे षण्मतस्थापनं पारमार्थिकस्तरे परब्रह्मणः विषये सिद्धान्तस्थापनं व्यावहारिकस्तरे सामान्यजनाः पारमार्थिकं सत्यं न ज्ञातुं प्रभवन्ति अत एव सामान्यानां कृते षण्मतस्थापनम् इति निर्गुणसगुणमार्गयोः द्वयोरपि मार्गदर्शनं कृत्वा शान्तिस्थापनं कृतवन्तः ते परन्तु अनन्तरकाले बहुः कालात् अनन्तरं 16th, 17th, 15th, 16th century तस्मिन् काले यद्यपि वैष्णवानां शैवानां मिथः स्पर्धाः अस्माकं चरितं भारतदेशस्य चरितं पश्यामः चेत् वयं पश्यामः तत्र वैष्णवानां शैवानां मिथः स्पर्धाः आसन्
ता स्पर्धाः वैदेशिकानाम् आगमनानन्तरमेव अभवन् वैदेशिकानाम् प्रभावः आसीत् तत्प्रभावेन तेषाम् आगमनानन्तरमेव अभवन् शङ्करसिद्धान्तस्य उपनिषत्सिद्धान्तस्य विस्मरणेन एव ता स्पर्धाः जाताः इति भाति अनन्तरं च अन्यः प्रश्नः कश्चन वर्तते अयं प्रश्नः अभ्यूहितः प्रश्नः अभ्यूहितः इत्युक्ते हैपोथेटिकल् क्वश्चन् परिशीलयामः यदि शङ्कराः शङ्करभगवत्पादाः अद्य अभविष्यन् यदि ते अद्य अस्माकं से देशे अभविष्यन् अद्य अजनिष्यन्त तर्हि किम् अकरिष्यन् अयं तु अभ्यूहनीयः ऊहास्पदः विषयः यथा तदानीन्तनकाले प्रतिपक्षभूतानां सिद्धान्तानाम् अध्ययनम् अकुर्वन् तेषां च मूल्याङ्कनं खण्डनं वा अकुर्वन् तथैव अद्यतनप्रतिपक्षसिद्धान्तानामपि अध्ययनम् अकरिष्यन् इति वक्तुं शक्नुमः अद्य यथा तदानीं कृतवन्तः अधुनापि एवमेव अकरिष्यन् इति वक्तुं शक्नुमः तेषां सम्मुखीकरणमपि परेषां सम्मुखीकरणमपि अकरिष्यन् तर्हि अस्माकं पुरतः प्रश्नः उदेति वयमपि शङ्कराचार्याणाम् अनुयायिनः एव कच्चिद् शङ्करभक्ताः वयम् एवं कुर्वन्तः स्म शङ्कराचार्याणाम् उपदेशं वयं श्रुतवन्तः परन्तु शङ्कराचार्यैः केन प्रकारेण आचरणं कृतं तेन प्रकारेण वयम् आचरणं कुर्मः वा इत्यपि प्रश्नः उदेति यदि अस्माभिः अन्यैस्सह सम्मुखीकर्तव्यं तर्हि अस्माभिरपि अन्येषां सिद्धान्तग्रन्थानाम् अध्ययनं करणीयं न केवलम् अस्माकं ग्रन्थानाम् अध्ययनं परन्तु अन्येषां ग्रन्थानामपि अध्ययनं करणीयम् अद्य अस्माकं पूर्वपक्षिणः स्वमतस्थापने अतीवश्रद्धालवः तदङ्गीकरणीयम् अस्ति अतीवश्रद्धालवः अस्माकं ग्रन्थानाम् अध्ययने जिज्ञासवः न केवलम् अध्ययने अस्माकं सिद्धान्तस्य निर्मूलने उद्युक्ताः ते दृश्यन्ते शतशः वैदेशिकसंस्कृतपण्डिताः दृश्यन्ते शतशः प्रायः सहस्रशः वैदेशिकाः संस्कृतपण्डिताः दृश्यन्ते प्रामाणिकाः ग्रन्थाः तैः रचिताः वयमपि सादरं तेषाम् उल्लेखमपि कुर्मः तेषां ग्रन्थेभ्यः उल्लेखनमपि वयं कुर्मः बहवः वैदेशीयाः अस्माकं परन्तु सर्वे अपि अस्माकं सिद्धान्तस्य वा अस्माकं संस्कृतेर्वा सपोर्टर्स् अथवा एवं न भवन्ति बहवः निन्दकाः अपि सन्ति बहवः वैदेशीयाः अस्माकं खण्डनं कुर्वन्तस्सन्ति कुतर्कान् उपस्थापयन्ति कुदृष्ट्या एव विषयान् परिकल्पयन्ति इत्युक्ते डिस्टार्शन् कुर्वन्ति तेषां खण्डने किञ्चिदिव वयं किञ्चिदिव अलसाः इति दृश्यते न कश्चित् एतादृशः पण्डितः दृश्यते यः लेटिन् जानाति वा अथवा हिब्रू जानाति अथवा पर्शियन् अथवा अरेबिक् जानाति वयं तादृशान् संस्कृतपण्डितान् न पश्यामः एव एवं स्थितिः वर्तते अन्यैः ज्ञातं नालेड्ज् इस् पवर् इति परन्तु अस्माभिः न ज्ञायते यद्यपि वयं भारताः भायां रताः इति किञ्चिदिव आत्मानं श्लाघयामः कस्मात् कारणात् श्रीशङ्कराः सिद्धान्तरक्षणे आस्थिताः कस्मात् कारणात् यदि अस्माकं तातपादैः अनुसृतम् अथवा पितामहैः गुरुभिः आदृतः धर्मः इति वा अन्यत् किमपि कारणं वर्तते वा कस्मात् कारणात् अस्माकं धर्मस्य रक्षणं करणीयम् इति द्रष्टव्यम् अस्माभिः उपनिषद्द्रष्टारः सत्यान्वेषणे एव निरताः तेषां पुरतः न कश्चित् अजेण्डा आसीत् एकस्य मतस्य स्थापनं करणीयं राज्यस्थापनं करणीयं राज्यस्य विस्तरणं करणीयम् इति न कश्चित् अजेण्डा तेषां पुरतः न कश्चित् आशयः तेषां पुरतः नासीत् स्वमतस्थापने ते न उत्सुकाः उपनिषत्सु यादृशः विचारः तत्त्वविचारः इत्युक्ते रेशनल् थाट् दृश्यते तादृशः अन्यत्र न विद्यते
अन्यासु संस्कृतिषु न दृश्यते। तपसा ब्रह्म विजिज्ञासस्व स्वयमेव आलोच्य सत्यं जानीहि। स्वयमेव आलोच्य अस्माकं पद्धतिः श्रवणं मननं निधिध्यासनं वेदान्तवाक्यानां श्रवणं तेषां मननमपि तेषां अनुशीलनं निधिध्यासनं इत्येतत् सर्वमपि स्वयमेव करणीयं भवति। अत्र न कश्चित् विश्वासः वर्तते एवं स्थितिः भगवतः एवं एवं गाड् एवं वर्तते त्वं शृणु त्वं तत् तस्मिन् वादे विश्वासं कुरु इति न वदन्ति। स्वयमेव परिशील्य जानीहि इति अस्माकं सिद्धान्तः। अन्यः कोऽपि मतः एवं न वदति, केवलम् अस्माकं संस्कृतौ एव संस्कृते एव एवं दृश्यते। अतः स्वकीयं मतम् इति अभिनिवेशः न, अपि तु सत्यस्य संरक्षणम्, इदं तु परमसत्यम् इति धिया अस्माकं धर्मस्य परिरक्षणं करणीयम्। वैदेशिकानां धर्मरक्षणविषये ज्ञानविषयिणी धर्मविस्तरणे ज्ञानविषयिणी चर्चा न दृश्यते एव। तेषां धर्मविस्तरणप्रचारे ज्ञानविषयिणी चर्चा न दृश्यते। अस्माकं मते वयम् अस्माकं सिद्धान्ते वयं वदामः सत्यं ज्ञानम् अनन्तं ब्रह्म इत्येव पारमार्थिकं सत्यम्। अत एव निर्गुणब्रह्मणः प्रतिपादनं केवलम् उपनिषत्सिद्धान्ते एव वर्तते। व्यावहारिकदृष्ट्या तु ईश्वरः कश्चिद्वर्तते, सोपाधिकब्रह्म कश्चिद्वर्तते इति वयं सोपाधिकब्रह्मरूपेण अङ्गीकुर्मः। परन्तु परेषां मते किं वर्तते? परेषां मते सोपाधिकब्रह्मैव पारमार्थिकसत्यमिति मन्यन्ते ते। कश्चन देवः एकत्र वर्तते, आकाशे एकत्र हेवेन् इति स्थानं वर्तते, अन्यत्र हेल् नामक कश्चन स्थानं वर्तते, स भगवान् तत्र हेवन् मध्ये वर्तते, कश्चन अन्यः कश्चन पुरुषः तत्र नरके वर्तते, नरकस्य नरकाधिपतिः अन्यः, देवलोकस्य अधिपतिः अन्यः, तयोर्मध्ये स्पर्धा वर्तते, तयोर्मध्ये निरन्तरं स्पर्धा वर्तते। अयं महाशयः अन्यत्र कार्यम् अन्यत्र राज्यं करोति, डेविल् महाशयः अन्यत्र राज्यं करोति, एवं तेषां सिद्धान्तः। परन्तु ये अस्मिन् सिद्धान्ते ते अभिनिवेशं कुर्वन्ति, प्रचारमपि कुर्वन्ति। अस्माकं जनाः विद्याधिकाः अपि बहवः, तेषां प्रचारेण प्रभाविताः इति अतीव खेदस्य विषयः, लज्जास्पदस्य विषयः। एवं स्थिते संस्कृतज्ञैः किं करणीयम्? शङ्करानुयायुभिः अस्माभिः शङ्करभगवत्पादेभ्यः स्फूर्तिं प्राप्य भगवत्पादानां सरणिम् अनुसृत्य कार्यसम्पादनं करणीयम् इति अहं मन्ये। अनन्तरं च वैदिकधर्मस्य परिरक्षणं, यदि वयं पश्यामः अस्माकं देशस्य चरितं पश्यामः चेत् वैदिकधर्मस्य रक्षणं सर्वदा आचार्यैरेव कृतं, न तु चक्रवर्तिभिः। अस्माकं चरितं यदि वयं पश्यामः चेत् अन्य यदि प्रपञ्चस्तरे वयं पश्यामः चेत् धर्मस्य रक्षणं चक्रवर्तिभिः कृतं, धर्मस्य प्रचारः धर्मस्य विस्तरणं तदपि चक्रवर्तिभिः राज्यबलेन कृतं, न तु सिद्धान्तबलेन। परन्तु अस्माकं देशे एवं नासीत्। वैदिकधर्मस्य परिरक्षणम् उपनिषत्सिद्धान्तस्य परिरक्षणं सर्वदा अपि पण्डितैः ऋषिभिः मुनिभिः एतैरेव आचार्यैरेव कृतं दृश्यते। अस्माकं चक्रवर्तयः कथम् अवर्तन्? ते सर्वेषां सिद्धान्तानां सर्वेषां धर्माणामपि समत्वेन आदरणं कृतवन्तः। अस्माकं देशे अपि बौद्धाः आसन्, तार्किकाः आसन्, अन्ये जनाः क्षपणकाः आसन्, सर्वानपि समदृष्ट्या एव आदृतवन्तः अस्माकं चक्रवर्तयः। राज्यसाहाय्येन विस्तरणं सिद्धान्तविस्तरणं न कदापि कृतम् अस्माकम् आचार्यैः, यथा अन्यत्र वयं पश्यामः। अन्ते अस्मिन् शुभावसरे कीदृशी स्फूर्तिः प्राप्तव्या अस्माभिः इति किञ्चित् विमृशामः। ईशावास्य उपनिषदः अयं मन्त्रः अतीव प्रसिद्धः, हिरण्मयेन पात्रेण सत्यस्यापि हितं मुखं, तत्त्वं पूषन् अपावृणु सत्यधर्माय दुष्टये इति मन्त्रम् इत्येवं मन्त्रं वयं जानीमः। तस्य अर्थः कः? सत्यस्य मुखं हिरण्मयेण पात्रेण अपिहितमिति। अत्र सत्यं नाम
उपनिषत् संस्कृतेः स्थितिः एव स्थितिः एवमेव वर्तते उपनिषत् सिद्धान्तस्य उपनिषत् संस्कृतेः स्थितिः एवमेव वर्तते सत्यस्य मुखम् उपनिषत् सिद्धान्तस्य उपनिषत् उपनिषत्सु यः यत् सत्यं प्रतिपादितं तस्य मुखं हिरण्मयेन असत्यप्रचारेण पिहितमिव दृश्यते अत एव तस्य अपाकरणम् अस्माभिरेव करणीयम् तत्त्वं पूषन्नपावृणु सत्यधर्माय दुष्टये इति तस्य अपावरणम् अस्माभिरेव करणीयम् यद्यपि ब्रह्मणः विषये परेषां सिद्धान्तः वा सिद्धान्ताः वा अतीव लघुतां यान्ति परेषां सिद्धान्ताः अतीव लघुसिद्धान्ताः तथापि प्रचारकोलाहलः महान् वर्तते प्रचारव्यवस्था अपि महती वर्तते अतः हिरण्मयपात्ररूपेण अस्माकं धर्मस्य स्थितिः हिरण्यपात्रेण अभिहितमिव अस्माकं धर्मस्य स्थितिः वर्तते राहुग्रस्तः सूर्य इव अस्माकं धर्मस्य स्थितिः भाति तस्य अपावरणं संस्कृतज्ञैः एव करणीयम् बौद्धानां किमित्युक्ते कुत इत्युक्ते बौद्धानां साङ्ख्यानां सिद्धान्तानां तुलनया बौद्धानां साङ्ख्यानां मीमांसकानां सिद्धान्तानां तुलनया आधुनिकसिद्धान्ताः अतीव अल्पतराः एते सर्वेपि सगुणब्रह्मवादिनः एव यद्यपि एक एव देवः इति वदन्ति स तु सगुणब्रह्म एव एवं वर्तते सोपाधिकः परिच्छिन्नः नेदं यदि इदम् उपासते इति इत्युक्तरीत्या तस्य खण्डनं कृतमेव अस्माकम् उपनिषत्सु परन्तु वयं तं विषयं न जानीमः अतः शङ्कराचार्याणां चरितस्य स्मरणेन तेषां यत् कर्म कृतं तैः यत् कर्म कृतं तस्य परिशीलनेन च अस्माकं कर्तव्यं किमिति वयम् अस्माकं पुरतः सम्यक् प्रतिभाति प्रागुक्तरीत्या अस्माकं धर्मस्य रक्षणं कर्तव्यमिति स्फुटतया अपि प्रतिभाति एवं स्फूर्तिं प्राप्य अस्माकमपि जन्म परिपूतं भवतु धर्मस्य विजयोस्तु इति वदन् अहम् उपसंहरामि।